इंद्र स्नेहलता गौरी महोदयेभ्यः नमः। सभासदेभ्यः नमः। आरंभे वैदिक प्रार्थना आसीत्, बहु उत्तमं। परंपरा संरक्षणं, भारतीय परंपरा अध्ययन केन्द्रस्य आरम्भः। वैदिक सभा आरंभे वैदिक प्रार्थना अस्माकं परंपरा। वैदिक परंपरा इत्युक्ते परंपरा द्वयमस्ति पुनः, शब्द परंपरा, अर्थ परंपरा इति। इदानीं केवलं वैदिक परंपरा इत्युक्ते शब्द परंपरा केवलं संरक्षिता, तदपि आवश्यकम्। अर्थ परंपरा विषये अपि चिन्तनं करणीयं। शब्द परंपरा अपि सामान्या न। वेदः पौरुषेय अथवा अपौरुषेय इति चर्चा अस्ति। पुरुष निर्मित अथवा अपुरुष निर्मित इति चर्चा। पश्चिमदेशीयाः वदन्ति, आधुनिकाः वदन्ति वेद पुरुष निर्मित इति। परन्तु अस्माकं भारतीयानां श्रद्धा पौरुषेय न अपौरुषेय, मानवनिर्मित न। यदा एकवारं स्वामी चिन्मयानन्दजी गीता व्याख्यानं करोति स्म, गीता ज्ञान यज्ञ समये एकः प्रश्नं पृष्टवान्। एतत् अपौरुषेय इति यदा वेदाः अपौरुषेयः इति यदा चिन्मयानन्दः उक्तवान्, सभिकः प्रश्नं पृष्टवान्, कथं तर्हि देवनिर्मित चेत् मानवः कथं प्राप्नोति इति। तर्हि चिन्मयानन्दजी एकम् उदाहरणम् उक्तवान्। इदानीं कुत्रापि एक आकाशवाणी केन्द्रे सङ्गीतप्रसारः भवति, भवान् गृहे रेडियो मध्ये शृणोति। तत् मुम्बै केन्द्रस्य ध्वनिं श्रोतुं शक्नोति, देहली केन्द्रस्य श्रोतुं शक्नोति, अथवा बेङ्गळूरु केन्द्रस्य श्रवणं साध्यं। कथं? यत् ट्यूनिंग करोति, यत् स्टेशन् ट्यूनिंग करोति तत् स्टेशन् शृणोति। अत्रापि तथैव। अत्र रेडियो मध्ये ध्वनितरङ्गः अस्ति, तत्र ज्ञानतरङ्गः अस्ति, ट्यूनिंग करोतु, प्राप्नोति इति। भवतु एकं व्याख्यानं। तो परंपरा संरक्षणार्थम् अत्र या भारतीय ज्ञान परंपरा अध्ययन केन्द्रस्य आरम्भः अभवत्। प्रथम अक्षरमेव पश्यतु, भारतीय इत्यत्र भा, भा इत्युक्ते प्रकाशः। भा शब्दस्य अर्थः प्रकाशः। प्रकाशः इत्युक्ते ज्ञानं। प्रकाशेन ज्ञानस्य अपरशब्दः प्रकाशः इति। प्रकाशस्य अपरशब्दः ज्ञानं। रथः, भायां रथः भारतः। भायां रथः इत्युक्ते ज्ञाने रथः। रथः इमर्स्ड। ए पर्सन और ए कम्युनिटी who is immersed in knowledge is Bharata. भारत शब्दस्य एषः अर्थः अस्ति। इंडिया शब्दस्य अर्थं वदतु। इंडिया शब्दस्य अर्थं वदतु। इंडिया शब्दस्य अर्थः नास्ति। भारत शब्दस्य एतादृश यः भारतीय ज्ञान मध्ये तल्लीनः रथः भारतः। तर्हि भारतस्य परंपरा का? ज्ञान परंपरा एव। तस्य भारतीय ज्ञान परंपरायाः उद्घाटनम् अभवत्। इदानीम् अत्र चिन्तयतु, दीपः नास्ति, प्रकाशः एव नास्ति। सर्वत्र दीपः नास्ति इत्युक्ते अन्धकारः। अन्धकारः इति किमपि नूतनं नास्ति। प्रकाशस्य अभावः अन्धकारः, तावदेव। अन्धकार इति लैट् इति अस्ति, प्रकाश इति एकमस्ति, परन्तु अन्धकार इति एकं वस्तु नास्ति। प्रकाशस्य अभावः। इदानीम् अत्र प्रकाशः आवश्यकः। किं करोति? एकं स्विच नोदनं करोति, दीपः न ज्वलति। अत्र एक स्विच नोदनं करोति, दीपः न ज्वलति। तत् स्विच नोदयति, दीपः न ज्वलति। यत्किमपि स्विच नोदनं करोतु, दीपः न ज्वलति। किमर्थं? तत्र मेन् स्विच ऑफ अस्ति। मेन् स्विच ऑन करोतु, सर्वदीपः ज्वलति। भारतस्य वर्तमान अन्धकारे दीपज्वालनाय बहुविध प्रयत्नः भवति, परन्तु दीपः न ज्वलति। किमर्थं? संस्कृतम् इति एक मेन् स्विच ऑफ अस्ति। तत् ऑन करोतु, समग्र भारतदेशे प्रकाशः भवति, अन्धकार निवारणं भवति। तद् अस्माभिः तदर्थं भारतीय ज्ञान परंपरा अध्ययन केन्द्रं मेन् स्विच ऑन करणार्थम् एतदस्ति। भारतीय ज्ञान परंपरा अध्ययन केन्द्रं महत् कार्यमिदं, सामान्यं न।
एतत् भारतीय ज्ञान परंपरा अध्ययन केंद्र द्वारा भारते सर्वत्र प्रकाश ज्ञान प्रकाशः भविष्यति इति मम आत्मविश्वासः अस्ति। परंपरा अपि ज्ञान परंपरा त्याग परंपरा इति परंपरा द्वयं भारतस्य वैशिष्ट्यं किम्? एकं ज्ञान परंपरा, द्वितीयं त्याग परंपरा। वाक्यद्वयं सा विद्या या विमुक्तये त्यागेनेकेन अमृतत्वमानुषुः। मुक्त्यर्थमपि ज्ञानम्, अमृतत्वार्थं त्यागः। सा विद्या या विमुक्तये इति प्राचीनवाक्यम्। आधुनिकं या विद्या सा नियुक्तये।